रविग्रहपञ्चरत्नस्तोत्रं जपाकुसुमसङ्काशं काश्यपेयमहाद्युतिं तमोरिं सर्वपापज्ञां प्रणतोऽस्मि दिवाकरं सूर्योऽर्यमा भगस्त्वष्टा पूषार्कसरितारविः गभस्तिमानजः कालो मृत्युर्दाता प्रभाकरः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः सृष्टा संवर्तको वह्नि सर्वस्यादिरलोलुपः ब्रह्मस्वरूप उदये मध्याह्ने तु महेश्वरः हस्तकाले स्वयं विष्णुं त्रयीमूर्तिदिवाकरः सप्ताश्वरतमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् ॐ ग्रहराजाय विद्महे कालादिपाय धीमहि तन्नो रविः प्रचोदयात् चन्द्रग्रहपञ्चरत्नस्तोत्रम् दधीशङ्कतुषाराभं क्षीरार्णवसमुद्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं कलादरः कालहेतुः कामकृत्कामदायकः दशाश्वरधसंरुढा दण्डपाणिर्धनुर्धरः चन्द्रारिष्टेतु सम्प्राप्ते चन्द्रपूजाञ्च कारयेत् चन्द्रध्यानं व्रपक्ष्यामि शान्तये शान्तयेष्पोज्जला नयनाज्यसमुद्भवः औदुम्बरनगावासा उदारो रोहिणीपतिः श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतच्छत्रधरं देवं तं सोमं प्रणमाम्यहं कुजग्रहपञ्चरत्नस्तोत्रं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् महीसुतमहाभागो मङ्गलो मङ्गलप्रदः महावीरो महाशूरो महाबला महाबलापराक्रमः भरद्वाजकुलोद्भूतो भूसुतो भव्यभूषणः मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदं नमस्ते महाशक्तिपाणे नमस्ते लसद्वज्रपाणे नमस्ते कटिन्यस्तपाणे नमस्ते सदाभीष्टपाणे चतुर्भुजां मेषवाहनं वरधां वसुधाप्रियं रत्नमाल्यां भरधरं तम् अङ्गारकं प्रणमाम्यहं बुधग्रहपञ्चरत्नस्तोत्रं प्रियङ्गुकलिकाश्यामं प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् आत्रेय गोत्रजो गोत्रजोऽत्यन्तविनयो विश्वपावनः चाम्पेयपुष्पसङ्काशं शारणश्चारुभूषणः सत्यवाक् सत्यसङ्कल्पा सत्यबन्धुस्सदादरः सर्वरोगप्रशमन सर्वमृत्युनिवारकः सिंहारूढं चतुर्भुजां खड्गचर्मगदाधरं सोमपुत्रं महासौम्यं सर्वार्थसिद्धिदम् बुधो बुधार्जिता सौम्य सौम्यः चित्तशुभप्रदः वरदाङ्कितमुद्रितं देवं तं सौम्यं प्रणमाम्यहम् गुरुग्रहपञ्चरत्नस्तोत्रं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं वराक्षमालां दण्डं च कमण्डलधरं विभुं पुष्यरागाङ्कितं पीतं वरधां गुरुं। वरदां गुरुम् अभीष्टवरदां देवं सर्वज्ञं सुरपूजितं सर्वकार्यर्थसिद्ध्यर्थं प्रणमामि बृहस्पतिं सदा आङ्गीरसाब्दसञ्जाता अङ्गीरसकुलोद्भव इन्द्रादिदेवो देवेशो देवताभीष्टदायकः ब्रह्मपुत्रो ब्राह्मणेषो ब्रह्मविद्याविशारदः चतुर्भुजसमन्वितं देवं तं गुरुं प्रणमाम्यहम् शुक्रग्रहपञ्चरत्नस्तोत्रं हिमकुन्दं मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् ಶುಕ್ಲಾಂಭರಂ ಶುಕ್ಲಮ್ಯಾಂ ಶುಕ್ಲಗಂಧಾಪಜ್ರಮಿಕ್ಯಭೂಷಾಢ್ಯಂ ಕಿರೀಟ ಮುಕುಟೋಜ್ವಲಂ ಶ್ವೇತಾಬರ ಶ್ವೇತವುಶ್ಚತುರ್ಭುಜಸಮನ್ವಿ ರತ್ನಸಿಂಹಾಸನಾರೂಢೋ ರಥಸ್ಥೋರ ಜತ್ರಭಃ ಭೃಗುರ್ಭೋಗಕರೋ ಭೂಮಿಸುರಪಾಲಲನತತ್ಪರ ಸರ್ವೈಶ್ವರ್ಯ ಪ್ರದ ಸ್ವಗೀರ್ವಾಣಗಣಸನ್ನು दण्डहस्तं च वरदां भानुज्वालाङ्गशोभितं अक्षमालाकमण्डलं देवं तं भार्गवं प्रणमाम्यहं शनिग्रहपञ्चरत्नस्तोत्रं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेषाय नमो नमः स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः ज्वालोर्धमकुटाभासं नीलगृध्ररतावहं चतुर्भुजं देवं तं शनिं प्रणमाम्यहम् ॐ कालरूपाय विद्महे वाराधिपाय धीमहि तन्नो शनिः प्रचोदयात् राहुग्रहपञ्चरत्नस्तोत्रम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं प्रणमामि सदा राहुं सर्पाकारं किरीटिनं सैम्हिकेयं कराळास्यं भक्तानामभयप्रदम् ಶೂರ್ಪ ಶೂರ್ಪಕಾರಾಸ್ತ ಗೋಮೇಧಾಪ್ರಿಯ ಮಾಷಾಪ್ರಿಯ ಕಾಶ್ಯಪರ್ಶಿ ನಂದನೋ ಭುಜಗೇಶ್ವರ ಆರೋಗ್ಯ ಮಾಯುರಕಿಲಾಶ್ಚ ಮನೋರಾಧಾನಮೋಪನಮಸ್ತುಭ್ಯ ಪ್ರಸಾದ ಕುರು ಸರ್ವ ಕರಾಳವದ ಖಡ್ಗರ್ಮೂಲವರಾನ್ವಿತೀಲಸಿಂಹಾಸಧ್ಯಾತ್ ರಾಹು ತಂ ಚ ಪ್ರಶಾಂತೇ ಕೇತುಗ್ರಹ ಪಂಚರತ್ನಸ್ತೋತ್ರ ಪಲಾಶುಷ್ಪಸಾರಕಗ್ರಹಮಸ್ತಕ ರೌದ್ರಂ ರೌದ್ರಾತ್ಮಕ ಘೋರಂ ತಂ ಕೇತು ಪ್ರಣಮ್ಯಹಂ ಧೂಮ್ರವರ್ಣ ಧ್ವಜಾಕಾರಂ ದ್ವಿಭುಜ ವರದಾಂಗದ ವೈಢೂರ್ಯಾಭರಣಂ ಚೈಢೂರ್ಯಮಕುಟಂ ಫಣಿಂ अन्त्यग्रहो महाशीर्षि सूर्यारिः पुष्पवग्रग्रही गृध्राननगतं नित्यं सर्वपलास्तये पातु नेत्रपिङ्गळाक्षः श्रुतिमे रक्तलोचनः पातुकण्ठं च मे केतु स्कन्दौ पातु ग्रहादिपः प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्राम्बरधरं देवं तं केतुं प्रणमाम्यहम् ನಮಃ ಸೂರ್ಯಾಯ ಚಂದ್ರಾಯ ಮಂಗಳಾಯ ಬುಧಾ ಚ ರಾಹವೇ ಕೇತು ನಮಃ